चतुर्थस्कन्धः अथ द्वितीयोऽध्यायः सेकेण्ड् चाप्टर् फ्रम् श्लोका 21 य एतन्मर्त्यमुद्दिश्य भगवती अप्रतिद्रुही गृह्यत्यज्ञ पृथक् दृष्टिः तत्त्वतो विमुखो भवेत् गृहेषु कूटधर्मेषु सक्तो ग्राम्यसुखेच्छया कर्मतन्त्रं वितनुते वेदवादविपन्नधीः बुद्ध्यापरा विद्यायिन्या विस्मृतात्मगतिः पशुः श्रीकामस्तोत्वतितराम् क्षोभस्तमुखोचिरात् विद्या बुद्धिरविद्याया कर्ममय्यामसौ जडः संसरन्त्विक एषामुम् अनुसर्वावमानिनम् विरश्रुतायां पुष्पिन्याम् मधुगन्धेन भूरिना मत्ना च उन्मतितात्मानः सम्मुह्यन्तु हरद्विषः सर्वभक्षाद्विजावृत्ये कृतविद्यातपोव्रताः युक्तदेहेन्द्रियारामा याचका विचरन्त्विह
शापम् कृत्वा द्विजकुलाय वै भृगुः प्रत्यसृजच्छापम् ब्रह्मदण्डं दुरत्ययम् भवव्रतधराय च एषतान् समनुव्रताः आखण्डिनस्ते भवन्तु शास्त्रपरिपन्थिनः नष्टशौचा मूढधियः तथा भस्मास्ति धारिणः विशन्तु शिवदीक्षायाम् यत्र दैवं सुरासवम् ब्रह्मज ब्राह्मणांश्चैव यद्यूयं परिनिन्दथ हेतुं विधारणं पुंसाम् अतः पाखण्डमाश्रिताः एष एव हि लोकानां शिवः पन्था सनातनः यं पूर्वे चानुसन्तस्तुः यत्र बालं जनार्दनः तद्ब्रह्म परमं शुद्धम् तथा वर्त्म सनातनम् इदर्त्ययातपाषण्डम् दैवं वो यत्र भूतराट् मैत्रेय उवाच तस्यैवं वदतः शापम् ऋगो स भगवान् भवः चक्र
निष्क्राम ततः किञ्चित् विमना इव सानुगः विश्वसुजस्तत्रम् सहस्रपरिवत्सरान् संविदाय महेश्वास यत्रेज्य ऋषभो हरिः आप्लुतौ अवभृतं यत्र गङ्गा यमुनयान्विता विरजेन आत्मना सर्वे स्वं स्वं धाम ययुस्ततः